सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं प्रथमस्कन्धः एकोनविंशोऽध्यायः। सूत उवाच महीपतिस्त्वत तत्कर्मघर्यं विचिन्तयन्नात्मकृतं सुधुर्मणाः अहो मया नीचमनार्यवत्कृतं निराकसी ब्रह्मणि गूढतेजसी ध्रुवं ततो मे कृतदेवहेलनाद् दुरत्ययं व्यसनं नातिदीर्घात् ततस्तु कामं त्वघनिष्कृताय मे यथा न कुर्यां पुनर्येवमद्धा अद्यैव राज्यं बलं रुद्धकोशं प्रकोपितब्रह्मकुलानलो मे दहद्वभद्रस्य पुनर्न मे भूत् पापीयसीद्धिर्द्विजदेवगोभ्यः स चिन्तयन्नित्तमताशृणोद्यथा मुनेः सुतोक्तो निवृत्तिस्तक्षकाख्यः स साधुमेनेन चिरेण तक्षकानलं प्रसक्तस्य विरक्तिकारणम् अतो विहाये मममुं च लोकं विमर्शितो हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवामधिमन्यमान उपाविशत्प्रायममर्त्यनद्याम् या वै लसत् श्रीतुलसी विमिश्र कृष्णाङ्घ्रिरेणोऽभ्यधिकाम्भुनेत्री पुनातिलोकान् उभयत्र शेषान् कस्तां न सेवेत मरीष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्भ्यां दद्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः स शिष्याः प्रायेण तीर्थाभिगमापतेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिर्वसिष्ठश्यवनः शरद्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च पराशरो गादिसुतोतराम उतत्य इन्द्रप्रमदेत्मवाहो मेधातिथिर्देवलार्ष्टिशेनो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिः द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतान् अभ्यर्च्य राजा शिरसा ववन्दे सुकोपविष्टेष्वततेषु भूयः कृतप्रणामः स्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता उपस्थितोऽग्रे अभिगृहीतपाणिः राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचाद् दूराद्विसृष्टं भत गर्ह्यकर्म तस्यैव मेघस्य परावरेशो व्यासक्तचित्तस्य गृहेष्वभीक्ष्णं निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमाशु दत्ते तम्मोपयातं प्रतियन्तु विप्रा गङ्गा च देवी धृतचित्तं ईशे द्विजोपसृष्टः कुहकस्तक्षको वा दशद्वलं घायत विष्णुगाताः
पुनश्च भूयाद् भगवज्ञनन्ते रतिः प्रसङ्गश्च तथाश्रयेषु महत्सु यां याम् उपयामि सृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राज्याद्यवसाययुक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूलास्ते समुद्रपत्न्याः स्वसुतन्यस्तभारः एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्गाः प्रशस्य भूमौ व्यकिरन् प्रसूनैः मुदा मुहुर्दुन्दुभयश्च नेदुः महर्षयो वै समुपागता ये प्रशस्य साद्विध्यनुमोदमानाः ऊचुः प्रजानुग्रहशीलसारा यद्वुत्तमश्लोकगुणाभिरूपम् न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु ये ध्यासनं राजकिरीटजुष्टं सद्यो जगुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महेद्य कलेवरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं यास्यत्ययं भागवतप्रधानः आश्रुत्य ददृशि गणवचः परीक्षिते समं मदुच्योद्गुरुचाव्यलीकम् आभाषतैनान् अभिनन्द्य युक्तान् शुश्रूषमानश्चरितानि विष्णोः समागताः सर्वत एव सर्वे वेदायता मूर्तिधरास्त्रिपृष्ठे निघातवामुत्र च कश्चनार्थ ऋते परानुग्रहमात्मशीलम् ततश्च वः पृच्छ्यमिमं विपृच्छे विश्रभ्य विप्रा इति कृत्यतायां सर्वात्मना म्रियमाणैश्च कृत्यं शुद्धं च तत्रामृषताभियुक्ताः तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया घामटमानोऽनपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेषः तं द्वयष्टवर्षं सुकुमारपाद करोर्बाह्वं सकपोलगात्रं चार्वायताक्षोर्नसतुल्यकर्ण सुब्रवाननं कम्बुसुजातकण्ठं निजगूढजत्रुं पृथुतुङ्गवक्षसम् आवर्तनाभिं वलिवल्गूधरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बभागुं स्वमरोत्तमाभम् श्यामं सदापेक्ष्य वयोऽङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयः स्वासनेभ्यः तल्लक्षणज्ञापि गूढवर्चसं स विष्णुरातो अतिथय आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता हि अबुधा स्त्रियोर्बका महासने सोपविवेश पूजितः स संवृतस्तत्र महान् महीयसां ब्रह्मर्षि राजर्षि देवर्षि संगैः व्यरोचतालं भगवान् यदेन्दुः ग्रहक्षतारानिकरैः परीतः प्रशान्तमासीनमकुण्ठं येधसं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्नावहितकृताञ्जलिः नत्वा गिरासूनृतयान्वपृच्छत् परीक्षुधुवाच अगो अद्य वयं ब्रह्मन् सत्सेव्याः क्षत्रबन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थकाः कृताः येषां संस्मरणात् पुंसां
सद्यः शुध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्श पादशौचासनादिभिः सान्निध्याद्ये महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेयप्रीत्यर्थं तद्गोत्रस्यात् बान्धवः अन्यथा ते व्यक्तगतेः दर्शनं नः कथं नृणां नितरां म्रियमाणानां संसिद्धस्य वनीयसः अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यमतो जप्यं यत्कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययम् नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते हि अवस्थानम् अपि गोदोहनं क्वचित् सूत उवाच एवमाभाषितः पृष्टः स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द ॐ इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां प्रथमस्कन्धे शुकागमनं नाम 19विंशोऽध्यायः इति प्रथमस्कन्धः समाप्तः। हरिः ओं तत्सत्।